स्वपद्भ्यो जागृतभ्यश्च वो नमः नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः नमः स्वाभ्यस्तवापदिभ्यश्च वो नमः नमः श्रेभ्यश्वपदिभ्यश्च वो नमः नमः आभ्यादिनेभ्यो विविध्यन्दिभ्यश्च वो नमः नमः उमानाभ्यस्तकृन्मदिभ्यश्च वो नमः नमः वृत्तेभ्यो वृत्तपदिभ्यश्च वो नमः नमः व्रातेभ्यो व्रातपदिभ्यश्च वो नमः नमः गणेभ्यो गणपतिभ्यश्च वो नमः नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमो महद्भ्यक्षुल्लकेभ्यश्च वो नमः नमो रथेभ्यो रथेभ्यश्च वो नमः नमो रथेभ्यो रथपतिभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमः नमः क्षत्रेभ्यः संवृत्रेभ्यश्च वो नमः नमस्तेक्षुभ्यो रथकारेभ्यश्च वो नमः नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमः नमः शुक्रदिभ्यश्च वो नमः नमः मृगयोभ्यश्वनिभ्यश्च वो नमः नमः श्वाभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमो नीलग्रीवाय च जितकण्ठाय च नमः कपर्दने च वित्तकेशाय च नमः सहस्राक्षाय च चलनमने च नमो गिरीशाय च शिविष्टाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो भ्रते च वर्षीय च नमो वृद्धाय च संवृद्धने च नमः अग्र्याय च प्रथमाय च नमः आश्रये च अजिराय च नमः शीघ्र्याय च शिव्याय च नमः ऊर्म्याय च वसन्याय च नमः स्रुतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च भगवाय च नमो जगन्याय च पुण्याय च नमः सभ्याय च प्रतिकरयाय च नमो याम्याय च क्षेम्याय च नमो गुरुवर्याय च कल्याय च नमः श्लोकाय च वसन्याय च नमो वन्याय च दक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च कृताय च नमः शूराय च अभिनन्दे च नमो वर्मणे च वरोधने च नमो बिल्वने च कवचने च नमः श्रुताय च कृतसेनाय च नमः दुर्दुभ्याय च अनन्याय च नमः द्रष्टवे च प्रपुषाय च नमः दूताय च प्रहिताय च नमो निशङ्गने च शिधिमते च नमः तीक्ष्णे च वैचायधने च नमः स्वायुधाय च सुधन्वने च नमः स्तृत्याय च पत्याय च नमः काट्याय च नित्याय च नमः स्तुत्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कुट्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमः वात्याय च रश्म्याय नमः वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपते च नमः उग्राय च भीमाय च नमः अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च नीयते च नमो गच्छभ्य केशभ्य नमस्काराय नमः चन्द्रे च मनवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च पुण्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतर्याय च लाद्याय च नमः श्रेष्ठाय च कैन्याय च नमः निगद्याय च प्रभयाय च नमः हिरण्याय च प्रपत्याय च नमः शीलाय च क्षणाय च नमः कपर्दने च बोधस्ताय च नमः घोष्टाय च गय्याय च नमः स्तल्प्याय च गय्याय च नमः काट्टाय च कवरिष्ठाय च नमो हृदयाय च निविष्टाय च नमः पादुंसव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च वर्णशब्दाय च नमः पगुर्मानाय च भिघ्नते च नमः आक्तिदते च प्रक्तिदते च नमः वक्रकेभ्यो दैवानगामृतेभ्यो नमः विक्ष्मेभ्यो नमः विचिन्तवत्केभ्यो नमः नृतेभ्यो नमामि वत्केभ्यः ग्राते अन्धसस्पते दरिद्रनिलयिता येषां पुरुषाणां येषां याते रुद्रशिवा तनुशिवा विश्वावेशी शिवा रुद्रस्वेशी जितानं जीवते विभक्ति वृद्धाय तवदे कवर्तने छेदरे प्रवरेवदिं यथा नश्चमस्ति पदे चतुष्पदे विश्वं भट्टत्राणे अस्मिन् रात्रं रूढावतर्वेश्वरेशदेवदे यच्छन्त्य यच्छुम्राय यज्ञापदशापद्रवणित मानवहन्तपद्मानपद्मानक्षन्द्रपद्मानक्षितं मानवदिपितरं मोतमातरं प्रिया मानस्पन्दरुलीशा मानस्तकेत्तनयमान आयुष्यमानो घोषमानाश्वेश्वरीरिशा वीरान्मतृतभामित्रवेदरिष्णमसाविधैमते आरात्ते गुरुमतप्रशैलेश्वरे नमस्तते अस्तु रक्षाचन अधीच देवव्रयरक्षण चर्मचिदिवराः त्वयैष्णतं गर्गसदैवानं ब्रह्मण्य हेममत्तं ब्रह्म मृडाचरित्रे रुद्रस्तवानो अन्यन्तेऽस्मिन् नमपन्तसेनाः परिणरुद्रशेखरुद्रविशेषधर्मत्रिगायोः अवस्थीरामद्वद्वस्तनष्टमे दुष्टकाय तनये मृडया मे दुष्टं शिवतमः शिवनस्तुमना भव
परमे वृक्ष आयुधं निधाय कृत्तिं मसानं आचार पिनाकं विवृदागहि विकरीत विलजतनमस्त्यस्तु भगवः यास्तु शत्रुमेत्यन्यमस्यवन्ताः सहस्राणि सहस्रबाहुस्पयेतः तसमीश्वर भगवः परिचिनां गात्रधि सहस्राणि सहस्रशिरुद्रादिभूम्यां तेषां सहस्रजनतन्वानि धर्मसि अस्मिन् महन्तर्निवयान्तरिक्षे भवादि नीलग्रीवाश्चितिखण्डः सर्व अधक्षमाजरः नीलग्रीवाश्चितिखण्ड दिवगुरुद्रोपश्रिताः ये वृक्षस्य सत्पञ्जरनीलग्रीवो विलोकितः ये भूतानामधिपतिविशिक्तः सर्वर्धन ये अन्येषु विद्यन्ते पात्रेषु विपतजनानां ये वधाम्बकरशलवृद्धयविधाः ये तीर्थानि प्रचरन्तकामन्तनिशङ्गनः या एकवन्तच विवच्च दिशा रुद्रावितस्तरे तेषां सहस्रयोजनतन्वानि धर्मसि नमो रुद्रेभ्यो ये पृथिव्यानि अन्तरिक्षे ये देवे येषां मन्वात्रिशतभ्यदश प्राचुर्दश दक्षिण दश प्रतिचितिर्दशोद्धिचिर्दशर्ध तभ्यं नमस्तनमृडयं तेयं विष्णो यच्छन दृष्टितं भोजं वेददामि ॐ